नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः संभवे
शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः
शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय
संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो
शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय
च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः
शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय ज मयस्कराय ज
नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च
नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय ज मयस्कराय ज नमः
शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च
नमः शिवाय ज शिवतनाय ज। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिव
शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च। ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय जमयस्कराय च नमः शिवाय च शिवतनाय च।
ज नमः शिवाय ज शिवतनाय ज ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च ॐ नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतनाय च